नं पुरस्कृत्य आगमानां प्रवृत्तिर्भवति। अत एव अत्र तत्त्वमसीति अहं ब्रह्मास्मि इति महावाक्यसंवादितम् आगमशास्त्रं दर्शयन् स्वप्रकाशानन्दचितिरूपां मातरं स्तौति। तो तत्त्वपदद्वयोः ऐक्यसन्धायिनी तत्पदस्य त्वं पदस्य अर्धेन संयोगहेतुभूता भवति शक्तिः। न्यायशास्त्रे में शक्तिः एवमेव भवति। ईश्वर इच्छया यस्य पदस्य यो अर्थः सा एव तस्य शक्तिः। तो एवं ईश्वर इच्छया तत्त्वात् तत् त्वम् इत्यादि पदानाम् ऐक्यविधायिनी या शक्तिः वर्तते सा एव भगवती स्वप्रकाशानंद चितिरूपा। महावाक्यसंवादितम् आगम सिद्धान्तं दर्शयन् स्वप्रकाशानंद चितिरूपां मातरं स्तौति। अक्षचक्रनिवहोर्कसंख्यया अक्षचक्रनिवहोर्कसंख्यया त्वं समर्थमिह योऽग्रसत्युमे संस्वमर्थमिह योऽग्रसत्युमे चित्चमत्कर्णनिर्भरः सते प्रति चिच्चमत्करनिर्भरात् सते प्रति प्रत्यगुल्लसति तत्पदं गतः। प्रत्यगुल्लसति तत्पदं गतः। अस्य अन्वयः एवं स्यात्। हे उमे अक्षचक्रनिवह अक्षचक्राणि ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि मनबुद्धि इत्याहत्य अर्कसंख्यया। अर्कः सूर्यः, सूर्यसंख्या 12 संख्यया स्वं समर्थमिह यो ग्रसत्युमे। ये पुरा यत् प्रोक्तम् अस्मिन् श्लोके तत्क्षयाय दशेन्द्रिय निविष्ट उद्धृतो इत्यादि अत्र दश मन बुद्धि इत्यादि आहत्य भवन्ति द्वादशः। द्वादशात्मकः अक्षचरकः अक्षचक्रं यः स्वं स्वमर्थं इह स्वमर्थं स्वं च स्वमर्थं विद अहमर्थं यो ग्रसत्युमे यः यः तत्पदे स्वं स्वात्मानं आत्मना अर्थम अपि ग्रसति। तत्र पदपदार्थयोः अहमर्थस्य स्वमर्थः अहमर्थः। अहमर्थं स्वं नाम अकारम् आरभ्य हकारपर्यन्तं मातृकाक्षराणि अहम् इति पदे निर्दिष्टाः। अहमेव स्वं। तो अहम् अपि येन ग्रस्तम् और अहमर्थम् अपि येन ग्रस्तम्। यो ग्रसत्यो मे चित्चमत्कर्णनिर्भरः सते तत्पदं गतः। येन अर्थं स्वं त्वमपि आत्मसात् कृतं स्वमर्थम् अपि आत्मसात् कृतम्। अर्थात चित्चमत्कर्ण चित्चमत्कृतिर्भवति। चित्चमत्कृतिः नाम स्वात्मविश्रान्तिः। स्वात्मविश्रान्तिनिर्भरः यः जनः येन स्वार्थम् अहमर्थम् अक्षचक्रं द्वादश रूपं 12 संख्याकम् अक्षचक्रं येन आत्मसात् कृतं, येन तस्य अहमर्थम् अपि आत्मसात् कृतं और स्वयं च चित्चमत्कर्णनिर्भरः विश्रान्तिं प्राप्तः यः सः ते सते प्रत्यगुल्लसति तत्पदं गतः। तो तत्र प्रत्यगात्मतया प्रतीपम् अंचति स्वाभिमुख्येन यस्य यह तत्पदं स्वाभिमुख्येन यत् तत्पदार्थः समुल्लसति तत्पदार्थं प्राप्तः। एवं विधः कश्चित् विरलः धीरः स्वं स्वमर्थं च अक्षचक्रं स्वस्मिन् प्रविलाप्य यः चित्चमत्कृति निर्भरः स्थितः स एव तस्मै तत्पदार्थः समुल्लसति। अर्थात् तत्पदार्थेन स आत्मानं स्वात्मा भेदेन तत्पदार्थं जानाति प्रत्यभिजानाति। एवमे अर्कसंख्यया 12 संख्यया परिच्छिन्नो यो वक्षनिवः शक्तिसमूह इह जगति त्वं स्वमर्थं विषयपञ्चकं ग्रसति भुङ्क्ते स तदुपाधिका। अत्र स्वमर्थं नाम विषयपञ्चकं। तत्र यदि
वचनादान गमन गमन विसर्ग आनंद और संकल्प अध्यवसाय एतान् आहत्य सर्वाणि अपि विषयानि इन्द्रियाणां विषयानि इति कश्चित् कल्पयेत् चेत् तर्हि अर्थे काचित् विसङ्गतिः न भवति। प्रत्यगदेहादिविलक्षणः सच्चिदरूपो जीवः ते यः इत्यनेन यः साधकः यः साधकः अणोः आत्मानम् एवं जानाति स्वं जानाति आत्मनः तत्र किं शून्य अपरप्रमातृत्व यः अपरप्रमाता आत्मानं परप्रमातृत्वं प्रमातृत्वेन जानाति कथं जानाति चित् चमत्करण निर्भरः चित् चमत्कृत्या चित् आत्मनः स्वसंविदाकार चिन्मात्रतया चैत्यवर्ज्य चिन्मात्रतया अवस्थितिं यः प्रत्यभिजानाति तेन साक्षात्कृतं येन चिद्रूपं यच्चमत्करणं विस्मयः योगभूमिका यथा आनन्दं प्राप्य जनाः अतीव विस्मिताः भवन्ति आश्चर्यान्विता जायन्ति एवमेव चित्तचमत्कृतिम् आत्मविश्रान्तिं प्राप्य जनाः विस्मिता अहो अहं नमो मह्यं यस्य मे नास्ति किञ्चन अथवा यस्य मे सर्वं यत् किञ्चित् सचराचर एवं विधा चमत्कृतयः अनुभूयन्ते एवं विधा विस्मयः भवति विस्मयो योगभूमिका प्रायशः के कैश्चित् स्मयः इति भवति स्मयः नाम अमर्षः अपि भवति किल स्मयः गतः स्मयः यस्मात् स विस्मयः तद्भवति योगभूमिका किन्तु अत्र विस्मयः योगभूमिका यतोहि चिच्चमते यत् चमत्करणं चमत्कृतिः नाम विश्रान्ति स्वात्मविश्रान्तः एतावन्तः स्वेदा यदा यथा कश्चित् जनाः प्रपञ्चे अतीव सत्यत्वबुद्धिं दधानाः प्रपञ्चैकदेशे किम् आनन्दम् अनुसन्ददन् सहसा जानीयात् यद् आनन्दं तु स्वयमेव स्वभावेव आनन्दात्मकं चित्चमत्कृति चिद्विश्रान्ति एव आनन्दः यदि जानीयात् स तावत् कालं स विषयेन्द्रिय तत्र अविद्या तत् कार्येषु प्रसक्तः आत्मानम् एव महो एतावन्तमहं कालं मोहेनैव विडम्बित तेन स चमत्कृतः भवति विषेन्द्रियसन्निकर्षजन्यं यत् सुखं तस्य लिलविषयां बहिर्मुखतया प्रवृत्तः तत्तु केवलं फलमात्रं स्वल्पं भवति आत्मानन्दचमत्कृतिः तु सर्वाधिका तस्मिन् तु किं भवति सातिशयं किञ्चित् कत्वं कादाचित् कत्वं कश्चिदपि निर्दिष्टं पूर्णं भवति तो एवं जाननः स किं करोति विस्मयं प्राप्नोति विस्मितः भवति तो यच्चमत्करणम् एव विस्मयः तेन परिपूर्णः सन् अतएव तत्पदं गतः शिवस्य पदं गतः तत्पदं शिवस्य ततः पदं तत्परिमार्गितव्यं किं वर्तते ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति अस्य पूर्वार्धः किमस्ति उत्तरार्धः अस्ति स्वामिचरणः पूर्वार्धः भवति असंगशस्त्रेण दृढेन छित्त्वा जी असंगशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं असंगशस्त्रेण दृढेन असंगशस्त्रेण यावत् किं बहिर्मुखप्रसरः न विच्छिद्यते देह इन्द्रियादिभ्यः इन्द्रियग्राह्येभ्यः और यद्वा एषु या यत् आनन्दभ्रमः यावत् न व्येति तावत् किं भवति तावत् तत्पदस्य अनुसन्धानं न सम्भवति एकवारं तत्पदस्य अभ्युपगमे सति बहिर्मुखतया वरं प्रसरः किं न स्यात् तेन योगिनः किमपि न व्येति सर्वदा वर्तमानोऽपि स योगी मयि वर्तते किन्तु आदौ विषयेभ्यः संहृत्य तत्र प्रत्यगात्मनि नियोज्य रूपमक्षीह तथोपलभ्यते नान्तो न चादिर्न कथां प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असंगशस्त्रेण दृढेन चित्वा अश्वत्थमेनं सुविरूढम् अश्वत्थम् नय समासः वर्तते अश्वत्थ नाम कश्चित् ये संसारवृक्ष एव अश्वत्थ अस्य नश्वरत्व अर्थात श्वः
न प्राप्यते इति अश्वरः अश्वत्थः श्वः न तिष्ठति चलायमानः नित्यसंसरणशीलः अश्वत्थः तो ईदृशम् अश्वत्थमेनं सुविरूढमूलं किन्तु तत्र वासनया तत्र अस्मिन् संसारे नश्वरत्वं कृतकत्वं नश्वरत्वं न प्रदीयते संसारे दृढम् अहमिदं ममेदं येषु सत्सु अहं न भवामि येषु सत्सु अहं भवामि असत्सु न भवामि इत्याकारकः भ्रमः न वियति तेन संसारे सत्यत्वबुद्धिः और शाश्वत बुद्धिः न विद्यते अश्वत्थमेनं सुविरूढमूलं तर्ह्येव विरूढम् तस्य छेदनं कथं स्यात् असङ्गशस्त्रेण असङ्गो ययं पुरुषः आत्मनः असङ्गत्व विमर्शेन भावनया अस्य छेदनं अश्वत्थसुग असङ्गशस्त्रेण दृढेन ततः पदं तत्परिमार्गितव्यम् यदस्य पूर्वं संसारवृक्षे वर्धमानः संसारे दन्द्रम्यमाणः यदि तत्पदं परिमार्गये चेत् तस्य एकः ये वर्तते प्रहसनिका वर्तते माथुराणां चतुर्वेदानां ये हि नौका कीलिकातः न विमोचिता अते रात्रिपर्यन्तं किं कुर्वन्ति ये चालयन्ति एव तं अस्य नाम किं भवति येन नौका चाल्यते तरणिः जी तो यावदायुः ते अहो यावद् रात्रिः ते चालयन्ति किन्तु तेषां नौका तटे निबद्धा एक किञ्चित् तिलमात्रमपि अग्रे न सरिता एवमेव यः अश्वत्थमूलं असङ्गशस्त्रेण संसारवृक्षं नश्वरं न छिनत्ति और एनं इतः संसारे अप्रसक्तः सन्नेव तत्पदं परिमार्जते अनुसन्दते तस्य निस्तरः नास्ति अतएव तत्पदं गतस्य शिवस्य पदं गतं सन् उल्लसति उल्लासं परमानन्दं विन्दति तत्र चित् चमत्करणनिर्भरः भक्त्यातिशयेनपि भवति भक्तिः शक्तिपातादिभिः मलानां क्षपणे सति आत्मनः आत्मनि किञ्चित् कत्वभ्रमः भवति आत्मनः सङ्कुचितत्वभ्रमः भिन्नवेद्यप्रथा और सुभाषो वासनामयत्वं तत्सर्वं शक्तिपातेन छित्त्वा तदनन्तरं मलानाम् अपाकरणे सति पाशानां छेदने छिन्ने पाशे स्वात्मानं प्रत्यभिजानाति आभिमुख्येन आत्मनः शिवत्वं जानाति तत्पदं गतस्य शिवस्य पदं गतः उल्लसति उल्लासं परमानन्दं विन्दति श्रवणं भवि स्वामीजी अक्षचक्रगतो जीवो यदाभ्यासवैराग्याभ्यां विषयेभ्यश्चित्तवृत्तिसन्ततिः अपनयति तद्विपरीतेन य एवं न करोति सः अक्षचक्रगतो जीवो वैराग्याभ्यां चित्तवृत्ति सन्ततिः अपनयति विषयेभ्यः चित्तवृत्तिसन्ततिः तत्र गीतासु पृष्टम् अर्जुनेन किमासीत् प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करं संचलम हि मनः कृष्ण प्रमाथि प्रमाथि बलवदृढं तस्याहं ग्रहं मन्ये वायुरिव सुदुष्करम् अभ्यासेन तु कौन्तेय वैराग्येन पतञ्जलि ऋषिश्चाह अभ्यासवैराग्याभ्यां तन्निरोधः अभ्यासवैराग्याभ्याम् अक्षचक्रगतो जीवः अक्षचक्रगतः नाम अंतःकरण संभिन्नत्वेन चक्षुरादिकार मार्गेण बहिर्निर्गत्य गडबडादीना सह ऐक्यं प्राप्तः यः जीवः बहिर्मुखतया तस्य विषयेभ्यः चित्तवृत्तिसन्ततिः अपनयति कथम् अभ्यासवैराग्याभ्याम् तो तत्र ये भक्तिः मातुः उपास्तौ मातुः एव सर्वं सम्पाद्यते भक्तेन केवलं माता एव स्तूयते तस्य अनुग्रहे सति सम्पूर्णं यत् दुर्लभं
अतीव दुस्संपाद्यम अपि योगफलं मंजसैव प्राप्यते। विषयेभ्यश्चित्तवृत्तिसन्ततिरपनयति तदा झटिति तत्पदं प्रेक्ष्य तव तुरीयं धाम विशति। नो चेत तो महत् यम नियमम् आरभ्य और किं भवति अष्टांग योगानुष्ठानेन किं भवति अशुद्धीनां क्षयः भवति। अशुद्धिक्षये सति किं भवति विवेक विवेक तत्र भवति ज्ञानदीप्तिः। ज्ञानदीप्ते सति विवेकच्छाति तदनन्तरं धर्मवेगनां समाधिर्भवति। तु तत्र धर्मवेगनां समाधिपर्यन्तं तु योगिनः तत्र महत् कष्टम् एव कष्टम् येन केनापि तत् सम्पादयितुं न शक्यते। विरलः कश्चित् एवं वरं प्राप्नुयात्। मातुरूपास्तौ मातुरूपासनया सर्वं मातृणा अंजसैव सम्पाद्यते इत्येव अत्र भेदः। आगमिकानां योगे और अष्टांग योगे हठ योगे वा अयमेव भेदः। यद्यपि तत्र लिखति कः हठयोग प्रदीपिकायाः टीकाकारः यत् यत् हठयोगे हठयोगस्य राजयोगः हठयोगस्य वयं दुरूमः आगमोक्तयोगः राजयोगस्य फलम्। तदा तस्य प्रशान्त परमचिरगगनता चिदुरूपा दीप्तयः चितिरूपायाः तव सामरस्यम् उपयान्ति इति विद्वदनुभवसिद्धम् अर्थं साधकानां विद्यालोभाय प्रदर्शयन् मातरं स्तौति। विद्यालोभाय तत्र भवति लोकसंग्रहाय जनान् अस्मिन् वर्तमनि प्रेरयितुम् अपि अस्य बहुकारः उच्छ्रयः एवं भवति। तो तम् उद्दिश्य मातरं स्तौति। तत्पदं झटति नीतसन्ततिः तत्पदं झटति नीतसन्ततिः प्रेक्ष्य देवि तव तुर्यधामगः प्रेक्ष्य देवि तव तुल्यधामगः विस्तरङ्ग परमाम्बरात्मगाः निस्तरङ्गपर मोरस्यमुपयान्ति दीप्तयः। सामरस्यमुपयान्ति दीप्तयः। दीप्तयः अस्य पादौ एकवारं पदसङ्गतिः स्यात्। हे देवी नीतसन्ततिः तत्पदं झटिति प्रेक्ष्य। नीतसन्ततिः तत्र विषयेन्द्रिय सन्निकर्ष परम्परायाः चित्तवृत्ति संतानं विच्छिद्य संतानं निरुध्य यत् तत्पदं प्राप्यते तत्पदस्य यत्र निर्विकल्पस्य तत्पदस्य यत् अभ्युपगमः भवति तं प्रेक्ष्य तत्पदः किं तव तुर्यधामगः। तुर्यधामे तव तुर्यधामे तत्पदस्य दर्शनम् अर्थात् साक्षात्कारः भवति। कीदृशं तत्तुर्यधामः यद्वा कीदृशं तत्पदं निस्तरङ्ग परमाम्बरात्मगाः। तस्मिन् तत्पदे तत्पदसम्बन्धे तुरीयधामनि परमाम्बरे चिदाम्बरे स्थूलाकाशे सूक्ष्माकाशे चित्ताकाशे चिदाकाशे और परमाकाशे परमाकाशे निस्तरंगे परमाकाशे आत्मतत्व संबंधिन्यः तव दीप्तयः। पुरा रुचिः तव रुचिः इति प्रोक्तं। रुचयः दीप्तयः अपि भवति। विमर्शरश्मयः भगवत्याः विमर्शरश्मयः पुनः मातृकाक्षराकाराः विमर्शरश्मयः सामरस्यम् उपयान्ति। तेन निस्तरंगेन तुर्यधामना तुर्यधामगताः परमाम्बरगताः तव दीप्तयः रश्मयः सामरस्यम् उपयान्ति। तत्र स्वपरा अवभेदः न भवति। स्वसंविदाकारः इत्यस्य व्याख्यानावसरे भगवान् भाष्यकारः लिखति आत्मनि संविधि स्वपर भेदाभावात् स्वसंविद परसंविद इति कल्पना नास्ति। तो तत्र स्वसंविद परस्वसंविद संविदाकारः स्वपर भेद वर्ज्या या अवस्थितिः दीप्तीनां विवर्षरश्मीनां तस्याः नाम सामरस्यम्। यद्वा परमेश्वरेण तो नित्य सामरस्यापन्ना भगवती चित्शक्तिर्भवति एव अतएव सामरस्यम् उपयान्ति दीप्तयः। हे देवी यदा जीवो विषयेभ्यः नीता अपनीता चित्तवृत्ति संततिः येन स तादृशो भवति। विषयेभ्यः
अर्थात विषयेन्द्रियसन्निकर्षजन्या प्रतीतिः तद् पंचविधाया वृत्तिः। अत्र अस्मिन् प्रसंगे पंचवृत्तयः तत् पंचभूतात्मिका पृथिवी अप तेज वायु आकाशात्मिका। अन्यथा तु प्रमाण विकल्प विपर्य निद्रा स्मृत्यात्मिकाः पंचवृत्तयः। पंचचित्तवृत्तयः तादृशो भवति तदा झटिति तत्पदं प्रेक्ष्य। ये तत्पदम् अत्र दृष्टुस्वरूपे स्थानं यस्मिन् स्वरूपे दृष्टा अवतिष्ठति तस्यैव नाम तत्पदम्। तत्पदं प्रेक्ष्य साक्षात्कृत्य तव तुर्यधामको भवति। जागृतादि अवस्थान् विहाय जागृतावस्थायां बहिर्मुख प्रसरः अंतर्मुखदशायां तत्र अन्यथा प्रसरः ग्रहण अग्रहण अन्यथा ग्रहण इत्यादीनि व्यावृत्य तव तुर्यधामगो जीवः अर्थात माया प्रमाता त्वया ऐक्यं प्राप्त जीव शिवः तदस्मिन् मातृका चक्र विवेके जीव शिवः परमशिवं प्राप्नोति। तव नाम अत्र देव्याः प्राधान्यात् तव तुर्यधामगः अर्थात जीव शिवः परमशिवेन ऐक्यं प्राप्नोति। तदा यस्य चिद्रूपा दीप्तयो निस्तरंग परमाम्बरात्मगाः प्रशांत परम गगन रूपात्मगाः सत्यः तव सामरस्यम् उपयान्ति इति योजना। तत्र चिद्रूपादित्ययः निस्तरंग परमाम्बर आत्मगाः परमाम्बरम् उपरि एकवारम् आगतः चिद्गगनात् अपि सूक्ष्मतरः भवति परमाम्बरम्। परमाम्बरे आत्म तत्र भवति आत्मनः आत्मविश्रान्तिः। यद्वा यथा उपरि अवोचाम आत्मविश्रान्तिः चित्तचमत्करण निर्भरः। चित्तचमत्कृति निर्भरता भवति परमाकाशे परमगगने परमाम्बरे। प्रशांत परमगगन रूपात्मगता परमगगने निस्तरंगता तत्र तरंगायम तरंगः भवति शिव किं नाम शिवदृष्टिरीत्या कुत्सितं भवति तरंगायमानः। बहिर्मुख सदृक्षोन्मेष दशा एव तरंगायमानः स्वमहिमिनी चित् चमत्कृति निर्भरः स्वात्मविश्रान्तिः भवति निस्तरंगः। पौर्णमासी शशधर इव यः प्रस्फुरन् निस्तरंगः स्वतः निस्तरंगः सन् अपि प्रस्फुरन्। यत्र प्रस्फुरन् तत्र स्वभावतः नास्ति। ताच्छिल्ये स्फुरणाताच्छिल्ये न भवति। ये क्वचित् कदाचित् कम्पते। दैवस्येष स्वभावोऽयम् आप्तकामस्य का स्पृहा। आप्तकामः भवति निस्तरंगः तस्य कापि स्पृहा नास्ति। चक्षुन्वेषः तस्मिन् नैव सम्भवति। तो तत् स्वात्मनि स्वात्मविश्रान्तिः एव भवति। चमत्कृतिः निस्तरंगता और तत्र किंचित तरंगाय ज्ञानेच्छा क्रिया इत्यादि शक्ति सबलितः शिवः इदानीं तरंगायमानः तत् केवलं तस्य लीलाविलास मात्रं भवति। तस्य बहुकारः आगमेषु स्पन्दकारिकादौ तस्य बहुकारः नास्ति। निस्तरंग परमाम्बरगता प्रशांत परमगगन रूपात्मगताः सत्यः तव सामरस्यम् उपयान्ति इति वाक्ययोजना। विमर्शरश्मयः अपि यत् वृत्तिविस्मरणं सम्यक् वेदान्ति प्रक्रियासु वृत्तिविस्मरणं सम्यक् समाधिरविधीयते। येन दृष्टः परं ब्रह्म येन दृष्टं परं ब्रह्म सोऽहमस्मि इति चिन्तयेत्। ये सोऽहमस्मि इति ब्रुवाणः स एवम् आम्रेडति येन यस्य भेदविभ्रमस्य तद्भेदभ्रम अवाकर्तुम् अहर्निशं किं वृत्तिं विना न तिष्ठन्ति क्षणमात्रं न तिष्ठन्ति वृत्तिं ब्रह्ममयीं विना। तो तत्र वृत्ति ज्ञानाधीनं तद्भवति केवल तत् शाक्तोपाये अंतरभाव तस्य शाक्तोपाये निश्चिन्तः किं चिन्तयति द्वितीयं यो न पश्यति। द्वितीयं स्वचित् चमत्करण निर्भरः यत्र द्वैतस्य सद्वितीयत्व कल्पना एव नास्ति। तेन महावृत्त्याकारा वृत्तिः अपि न आसाद्यते। तर्हि एव प्रोक्तं सामरस्यम् उपयान्ति। वृत्तयः
अर्थात चर्वमनोवृत्तिः अपि अन्यान् वृत्तीन् अज्ञान तत्कार्यं नाशयित्वा स्वतः अपि विश्रमते तदनन्तरं भवति स्वसंविदाकारतया स्वप्रकाशात्मना अवस्थितिः। क्यों जी वही वर्ड जी समीचीनं जी समीचीनम् आदिसर्ग समखण्डवर्जिता आदिसर्ग समखंड वर्जिता स्वस्वरात्मरुचिचक्रगामिनी स्वस्वरात्म रुचि चक्रगामिनी व्यक्ततत्परतया स्थितं बहिः व्यक्त तत्परतया स्थितं बहिः तावकार्थरुचिचित्तचक्रमम्बिके बहिः तावकार्थरुचिचक्रमम्बिके। तावकार्थ रुचि चक्रमंबिके। तो यत् रुचिचक्रम दीप्तिचक्रम यत् सामरस्यम आपद्यते निस्तरंग और चमत्कृति निर्भर दशायां निस्तरंगतया सामरस्यम आपन्नाः ता दीप्तयः कीदृश्यः बहिस्थित चक्रद्वयाधिष्ठात्री मातरं स्तौति। आदिसर्ग समखंडवर्जितम अखंड चक्रम सखंड चक्रम खंड चक्रम पुरा व्याख्यातम अखंड चक्रम इदानीम अखंडम अकारादि क्षकारांत अकारादि क्षकारांता भवन्ति अखंड चक्रम और तत्र षण्ढान्निसार्य और एकादश एकादश कृत्वा तद्भवति सखंड चक्र। आदिसर्ग समखंडवर्जितं स्वस्वरात्मरुचि चक्रगामिनी व्यक्त तत्परतया स्तंभहि तावकार्थ रुचि रुचिचक्रम अंबिके अंबिके तव अर्थ रुचिचक्रम कीदृशं बहिस्थितम्। शब्दयोः अंतरंगत्वं शब्दयोः शब्दानां बुद्धिसन्निविष्टत्वं वर्तते अर्थस्य बहिरंगत्वम् अपि साधारणतया मन्यते यद्यपि वैयाकरणैः न स्वीक्रियते। नैयायिकमतेपि बुद्धिसन्निविष्टा एव भवन्ति अर्थात् बुद्धिसन्निविष्टा भवन्ति बहिस्थिताः आचार्य बहिस्थिता एव अर्थः बहिर्भूता एवम् आचार्य। एतद्दिनं येषां तत्र विचारः चलति स्म कारकप्रकरणे नागेशभट्टस्य मते बुद्धिसन्निविष्टाः तत् केवलं शक्त्यार्थनिरूपणे एव भाव्यते। एवम् आचार्य मरीचिका जलम तडाग जलम एकम कथम भवितुमर्हति नैयायिकानां मते। नैयायिक आददिता तु अत्र कथं कथं गगनकुसुमात् भवति कुसुमस्य कः सद्भावविशेषः गगनकुसुमात् भवति कुसुमस्य। येषां मते इमेव सत्ख्यातिवादिनः भवन्ति किन्तु गगनकुसुमात् तत्र भवति किन्तु अत्र प्रसङ्गः आदिसर्गसमखण्डवत् व्यक्त तत्परतया स्तं बहिः अर्थचक्रस्य बहिरंगत्वम् और अस्य शाब्दी सृष्टिः अंतरंगता। हे अंबिके तव आदिसर्ग समखंड वर्जित स्वस्वरात्मरुचि चक्रगामिनी आदीनां रस्वाकारादीनां यः सर्गः अकारादि ह्रस्वानां यः सर्गः समो यः खंडो दीर्घो दीर्घे अकारस्य ह्रस्वे अकार रूपो अवयः तेन वर्जितो यः स्वस्वरः स्वस्य स्वस्या मातुर्वाचको ह्रस्व एकार रूपः स्वरस्तदात्मकं यदरुचिचक्रं प्रकाशचक्रं चक्राकारः प्रकाशस्तद्गामिनी तदधिष्ठात्री। आदिसर्गः अकारादिसर्गः इति अकारादि ह्रस्व तत्र ये वर्तते महा कस्मिन् प्रत्याहारानिके अस्य अकारादीनां ह्रस्वदीर्घ इति अस्य शास्त्रार्थः वर्तते। आदीनां ह्रस्वकारादीनां यः सर्गः समो यः खण्डो दीर्घ एकारस्य ह्रस्व एकार रूपो अवयवः तेन वर्जितो यः स्वस्वरः तद्भवति खण्डचक्रः। ये पुरा अस्माभिः अधीतं 50तमे प्रकाशचक्रं तस्य नाम रुचिचक्रं भवति चक्राकारः प्रकाशस्तद्गामिनी तदधिष्ठात्री।
तावकार्थ रुचिचक्रम तावकम तदीयम यदर्थात्मकम प्रागुक्त स्वरार्थ रूपम रुचिचक्रम बहिर्व्यष्टि शरीरात् बहि समष्टि शरीरे व्यक्त तत्परतया अर्थ रूपेण व्यक्तो यह स प्रागुक्त स्वर तदभिन्नतया स्थितमस्ति। ये अर्थ रूपेण व्यक्तः अर्थात व्यष्टि समष्टि शरीरे येषां व्यष्टि शरीरे अन्तः इति उक्ते व्यष्टि शरीरम और समष्टि शरीरम इति बहिर् बहिर् शरीरे व्यक्त तत्परतया अर्थरूपेण व्यक्तः इति समष्टि शरीर विवेक्षया एवं अर्थः कृतं विभ्यः। स्वरः तदभिन्नतया स्थितम् अस्ति। तथा च अयं पद्यस्य परमार्थः व्यष्टि शरीरे ह्रस्वेकार स्वराकारेण स्थितं यद् रुचिचक्रं तदधिष्ठात्रीत्वं व्यष्टि शरीरात् बहिः समष्टि शरीरे प्रागुक्त स्वरार्थ रूपेण स्थितं यद् रुचिचक्रं तदधिष्ठात्र रूपेण च तोएव अंतर्बहिश्च स्थिता। अर्थात अर्थरूपेण व्यष्टि शरीरे समष्टि शरीरे अंतः बहिश्च भवति एव स्थिता। मनसि जासु बहिः प्रसरासु च इति विचिन्त्य शिवे शमिता शिवे स्तुतिजपार्जन चिंतन वर्जिता न खलु काचन कालकलास्ति। इदानीं चिदाकाशस्थिता निर्विकल्पमरीचय एव शक्त्या करणेन स्फारिताः पूर्णत्वं दधुः इति प्रकर्षं प्रतिपादयन्नाह। ये चिदाकाशस्थिताः निर्विकल्पमरीचय एव शक्त्याः करणेन स्फारिता पूर्णत्वं दधुः। सा चिदाकाशे स्थिता निर्विकल्पमरीचयः विमर्शरश्मयः शक्त्याकारेण शक्त्या करणेन स्फारिताः प्रथां प्राप्ताः पूर्णत्वं दधुः इति प्रकर्षं प्रतिपादयन् आह। निर्विकल्प परमाम्बराश्रया उज्जिते तरपदास्पृशस्तव हारिता हि यदि पूर्णता मधुः संभ्रमं जगति बाह्यमीश्वरे तत्र निर्विकल्प परमांबरे या इतर पदाः तव तव रश्मयः यदि स्फारिताः यदि पूर्णतां प्राप्ताः तत्र बाह्यम् ईश्वरे ये अत्र बाह्यम् ईश्वरे पूर्णतां दधुः अर्थात् परावाग्वपुषा विमर्शस्य पूर्णत्वं मध्यमादिरूपेण तत्स्फुरणं स्वातन्त्र्यविलासः भेदविलास साहित्येपि पूर्णतायाः क्षत्याभावात् तत्र परा एव पश्यन्ति मध्यमादिदशासु आपन्ना अतत्त्वतो विवर्तते अतत्त्वतो परिणमति नाम यथा तत्र विवर्ते भवति अधिष्ठाने परिणामः न भवति एवं परा पश्यन्ति मध्यमा और वैखरी दशासु आपन्ना अपि परायां विकृतिः नैव एवं परायाः यत् पूर्णत्वं तत् सर्वासु दशासु पूर्णत्वम् एव भवति और तत्र तस्मिन् परायां संकोचः न भवति। तो एवं क्षत्याभावात् पूर्णत्वं पूर्णता मधु संभ्रमं जगति बाह्यमीश्वरे संभ्रमं तत्र ये विजृम्भमात्रं चस्य अथायं मान्तरो ज्ञात्वा सूक्ष्मे वागात्मनि स्थितः वक्तये स्वस्य रूपस्य शब्दत्वेन विवर्तते। तो अत्र शब्दत्वेन विवर्तते इत्युक्ते अस्य ये अलंकार सर्वस्वं केन लिखितं तो शिवम मणि जी तर भाना है भाना दंडी व सर पे भाना दंडी व रुयक अत्ये रुयक तस्य स्वशास्त्रस्य मंगलाचरणे स पश्यन्त्यादीनां परायाः एव विवर्तत्वं यतो हि परा पूर्णा अतएव पश्यन्ति दशाम् आपन्ना अपि परायाः पूर्णत्वस्य क्षतिर्न भवति इत्यस्य श्लोकस्य आश्रयः तस्वा विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने
चिदानंद घन स्वात्मा परमात्मा रूप passing it, but Ever back.